शतनामस्तोत्रम्। ॐ श्री गुरुभ्यो नमः। हरिः ॐ। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदस्थिता देवी मुद्रा प्रदायकः अशोकवनिकाच्छेत्ता सर्वमाया विभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसकारकः परविद्या परिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वालसन्नद्ध लम्बमानसिकोज्ज्वलः गन्धर्वविद्या तत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरिसुतः सीताशोकनिवारणः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता काञ्चनाभः पञ्चवक्त्रो महात्तपः लङ्किणी भञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादन शैलस्थो लङ्कापुरविदाहकः सुग्रीव सचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजः रामचूडामणिप्रदः कामरूपी पिङ्गळाक्षो वार्तिमैनाकपूजितः कबलीकृत मार्ताण्ड मण्डलो विजितेन्द्रियः रामसुग्रीव सन्धाता महारावणमर्दनः स्फटिकाभो वागदिशो नवव्याकृति पण्डितः चतुर्बाहुः दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन नगाहर्ता शुचिर्वाग्मी दृढव्रतः कालनेमि प्रमतनो हरिर्मर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदापहृत् योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदंष्ट्रो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित् प्रहीता मोघ ब्रह्मास्त्रविनिवारकः पार्थध्वजग्र संवासी शरपञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धनः सीता समेत श्रीरामपादसेवा दुरन्धरः इत्येवं श्रीहनुमतो नाम्नाम् अष्टोत्तरं शतं यः पठे शृणुयात् नित्यं सर्वान् कामान्नुवाप्नुयात् इति श्रीकालिका रहस्ये आञ्जनेयाष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्। श्री आञ्जनेय ध्यानश्लोकम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगता अजाढ्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। सर्वानिष्टनिवारकं शुभकरं पिङ्गाक्षमक्षापं सीतान्वेषणतत्परं कपिवरं कोटीन्दुसूर्यप्रभं लङ्काद्वीपभयङ्करं सकलदं सुग्रीवसम्मानितं देवेन्द्रादिसमस्तदेव विनुतं काकुत्स्थं धूतं भजे। इति श्री आञ्जनेय ध्यानश्लोकं सम्पूर्णम्। ॐ
नमो भगवते वासुदेवाय नमः। ॐ श्री कृष्णार्पणमस्तु।